मीरा महोदय। ॐ वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम श्री गुरुभ्यो नमः। आम् तु अहम् आरम्भं करोमि, तदनन्तरम् अहं पृच्छामि, क्रमशः वयं वदामः। मम नाम अनुराधा अस्ति। अहम् ऑस्ट्रेलिया देशे वसामि, सिड्नी समीपे, सिड्नी नगरसमीपे वसामि। अहम् अत्र पाठशालायां गणितशिक्षिका अस्मि। इदानीम् अहम् अस्माकं सम्भाषण वर्गस्य अपि शिक्षिका भूत्वा अत्र अस्मि। तो बालाजी महोदय, भवान् वदति वा? नमस्ते। नमो नमः महोदय। मम क्रम वा? भवानेव, बालाजी कृष्णमूर्ति इति। मम नाम बालाजी। अहम् ऑस्ट्रेलिया देशे अड्लेड् नगरे वसामि। अहम् एकं बयोएनालिटिकल् स्थापने कार्यं करोमि। सम्यक्। भवान् कुत्र पर्यन्तं पठितवान् अस्ति इदानीं पर्यन्तं संस्कृते? अहं मेड्रास् संस्कृत डिजिटल कैंपस जानाति वा? आम् जानामि। तत्र प्रवेशिका तत् प्रथमम् अस्ति खलु? प्रथमस्तरः प्रवेशिका द्वितीयतरतः पर्यन्तं कृतवान्। ओ सम्यक्। तत्र द्वितीयस्तरे तु समासः अपि भवति खलु? समासः अपि भवति, कर्तरि प्रयोगः अपि भवति। सम्भाषणं कर्तुम् इच्छामि। बहु सम्यक्, उत्तमं, धन्यवादाः। शैलेश महोदय, भवान् वदति वा? मम नाम शैलेशः। अहं लण्डन् नगरे वसामि। अहं निवृत्तः अस्मि। संस्कृतं किञ्चित् जानामि, किन्तु सम्भाषणं मम सम्भाषणं सम्यक् नास्ति। सम्यक् नास्ति इति कथं वक्तुं शक्यते? सम्यक् रीत्या वदति इदानीं। किञ्चित् वक्तुं शक्तुं फ्लुएन्सि नास्ति। चिन्ता मास्तु। ह्यः एकः वर्गः आसीत्, सम्भाषणवर्गः एव आसीत्। तत्र मम अपि सम्भाषणं न अभवत्। चिन्ता मास्तु। अभ्यासं भूत्वा भूत्वा भवति। स्वप्ना महोदय, भवती वदति वा? नमस्ते, मम नाम स्वप्ना। अहं ह्यूस्टन् नगरे अमेरिका देशे वसामि। सम्भाषणं कर्तुम् इच्छामि। सम्यक्। भवती लता मध्ये अस्ति वा? लता पूरयित्वा इदानीं लता and the other one मालती एव। मालती अपि पूरितवती वा? ओ सम्यक्, उत्तमं। तु इदानीं कमलं मध्ये अस्ति वा? कमलं I enrolled but continue पञ्चीकरणं अस्ति। तत्र अग्रे न गन्तुं शक्तवती वा? अग्रे न गन्तुं शक्नोमि। शक्नोति वा? आम्। समयस्य क्लेशः वा? It was very hard for me. So तत्र कमलं तत्र पाठ्यक्रमे ये विषयाः सन्ति तत् अवगन्तुं न शक्यते वा? आम्, चिन्ता मास्तु, चिन्ता मास्तु। पुनः अग्रे पुनः पञ्चीकरणं करोतु, भविष्यति तेन। सस्यं पञ्चीकरणं करोमि। सस्यं मध्ये वा? किमर्थं? भवती मालती I want to start from again. फौण्डेशन् तः आरम्भं करणीयं वा? सम्यक्, उत्तमम्। सुमीत् महोदय, भवान् वदति वा? नमस्ते। Namaste. In fact, this is my first class.
I had read Sanskrit way back in my 8th standard, 25-30 years back. किञ्चित् So तत्र I will प्रयत्नं try. करोतु संस्कृतेन वक्तुं प्रयत्नं करोतु मम नाम सुमित त्रिपाठी अस्ति। सम्यक् अहं दुर्गनगरे छत्तीसगढ़ राज्ये भारत देशे वसामि। सम्यक् And I'm a medical teacher by profession. I'm बहु professor in a सम्यक् medical college. आम् बहु सम्यक् धन्यवादः भवान् आर्षसेवाकेन्द्रे अन्यासु कक्षासु No, पञ्जीकरणं कृतवान् वा न वा केवलम् this is my अत्रैव वा first. अत्रैव Yeah. सम्यक् भवान् पश्यतु कथं भवति इति कथं किमपि अस्ति चेत् कृपया पृच्छतु धन्यवादः रामचन्द्रन् महोदय भवान् वदति वा मम नाम रामचंद्र। मैं भारतदेशे कोयम्बत्तूर नगरे वसामि। एकं वृद्धसदने वसामि। मम कार्यं निवृत्तः स्वामी परमानन्दस्य आङ्ग्लभाषायां लेक्चर्स् क्लासेस् टङ्कण कृतं करोमि। फ्रम् ऑडियो टु टेक्स्ट। संस्कृतेन वा संस्कृतं न संस्कृतेन टङ्कण ट्रान्स्क्రైబ్ not आङ्ग्लभाषायां ट्रान्स्क्रिप्शन् वा English to English audio to text transcribing सम्यक् Vedanta lectures. ओ बहु सम्यक् भवान् अत्र वेदान्ततः किञ्चित् उदाहरणानि वक्तुं शक्नोति सम्यक् उत्तमं धन्यवादाः महोदय भवानपि मालती कक्षां पर्यन्तं पूर्णं कृतवान् तु इदानीं कमलं मध्ये अस्ति वा भवान् कमलं मध्ये टङ्कणे कृतं दुष्कृतं परन्तु पश्यामि उत्तमं महोदय धन्यवादाः इदानीम् अस्माकम् एका पुरातनी छात्रा रमा महोदय वदतु महोदय मम नाम रमा अहं त्रिवियार् ग्रामे वसामि अहं गृहकार्यं गृहे गृहिणी अस्ति कार्यं तदेव महान् कार्यमस्ति महत् कार्यमस्ति उत्तमं महोदय आम् धन्यवादाः आम् रीता महोदय सा अपि अस्माकं पुरातनी छात्रा वदतु महोदय मम नाम रीता अहं आर्षसेवाकेन्द्रस्य छात्रा अस्मि इदानीं मम वास्तविकपरिचयः अस्ति मालती कक्षां पूरयित्वा अहं कमलं हेतु पञ्जीकरणं कृतवती इदानीं शिक्षिका अपि अस्ति खलु आम् I did volunteer for सस्यं कक्षा बहु सम्यक् उत्तमं महोदय धन्यवादः मम प्रथमः प्रयासः अस्ति आम् सम्यक् भविष्यति धन्यवादः भवानी महोदय भवती वदति वा नमस्कारः महोदय मम नाम भवानी अहं भारतदेशे हैदराबाद नगरे वसामि अहं संस्कृतभारत्याः कोविदां कृतवती सम्यक् आम् 4 वर्षीय पूर्वं कृतवती इदानीं स्मृतवती स्मरणे अस्ति वा किञ्चित् एव न बहु सम्यक् अहम् इदानीमेव समापितवती मम स्मरणे किमपि नास्ति बहु सम्यक् महोदय आम् तु गृहिणी अस्मि बहु सम्यक् तु भवती अपि अस्माकं सर्वेषां किं पठनार्थं पाठनार्थं साहाय्यं कर्तुं शक्नोति उत्तमम् इदानीमेव अस्माकं कम्युनिटी मध्ये आम् 2 शिक्षार्थिनः पाठनम् आरम्भं कृतवती संस्कृतं वा बहु सम्यक् तत्र संस्कृतं पाठशालायाः संस्कृतं वा न संस्कृतभारत्याः प्रवेश एग्जाम् बहु सम्यक् उत्तमं महोदय
शुभाशयाः। कञ्चन महोदय, अस्माकं पुरातनी छात्रा, कृपया परिचयं ददातु। नमस्ते, मम नाम कञ्चन। अहं UAE देशे दुबै नगरे वसामि। अहं गृहिणी च पत्युः स्वस्य कार्य सहायं करोमि। अहं मालती पर्यन्तं कृतवती। इदानीं कमलं कृते पञ्जीकरणं कृतवती। बहु सम्यक्। आम्, धन्यवादः महोदय। आम्, धन्यवादः। सन्ध्या महोदय, भवती वदति वा? नमस्ते। नमस्ते। मम नाम सन्ध्या। अहं भारतदेशे कर्नाटकराज्ये सुब्रह्मण्य इति ग्रामे वसामि। अहं BCom कृत्वा MA संस्कृत जायिन् कृतवती। ओहो। संस्कृतभारत्याः प्रवेशपरीक्षायाम् उत्तीर्णा अस्मि। बहु सम्यक्। MA संस्कृत मध्ये इदानीं पठन्ती अस्ति वा? आमाम्। ओ, आरम्भम् अभवत् वा तत्र पाठ्यक्रमम्? आम् आम्। एतस्मिन् सेमेस्टर् मध्ये काः कक्षाः भवन्ति? व्याकरणशास्त्रं, रघुवंशकाव्यं, भारतीयदर्शनं, तत्र भारतीयदर्शनानां तत्र परिचयं वा? परिचयं प्राप्यते वा? परिचयः प्राप्यते? दर्शन अस्ति खलु, बौद्धधर्मः, जैनधर्मः, तदेव। सम्यक्। तत्र व्याकरणकक्षायां किं लघुसिद्धान्तकौमुदी वा? आम्, लघुसिद्धान्तकौमुद्यां लकार। ओ, लकारं वा? ओ, भवती तु पूर्वं तु BA सम्पूरितवती वा? BCom कृतवती। BCom मध्ये संस्कृतं सब्जेक्ट दूसरी भाषा। ओहो, बहु सम्यक्। तत्र अन्यत् सर्वं लघुसिद्धान्तकौमुद्याः सर्वे तत्र सन्धीनां तत्सर्वं कृतमस्ति वा पठनं? नेक्स्ट् सेम् अस्ति इति चिन्तयामि। बहु सम्यक्, उत्तमं। भवती अस्माकं कृते भवती एव सूत्रं ददातु। बहु सम्यक्। सूत्राणि उत्तमं महोदय, धन्यवादाः। सौम्या कुमार महोदय, भवती वदति वा? नमस्ते, मम नाम सौम्यकुमारः। अहं मैसूरुनगरे कर्नाटकराज्ये वसामि। अहं निवृत्त समाजशास्त्र उपन्यासकः। ओहो, आम्, सम्यक्। तत्र मैसूर् यूनिवर्सिटि बहु सम्यक् भवति खलु? तत्र तेषां संस्कृत आम्। भवान् गच्छति वा? शतमानोत्तर पूर्व विश्वविद्यानिलयः, मैसूरु विश्वविद्यानिलयः। आम्, उत्तमं। भवान् कुत्र पर्यन्तं पठितवान् अस्ति संस्कृते? I have read till degree, but I can read and write Sanskrita, but सम्भाषणं आमाम्, अस्माकं सर्वेषां कृते तदेव क्लेशः महोदय। बहु सम्यक्, उत्तमं। सर्वम् अवगच्छति भवान्, परन्तु वक्तुं केवलम् अभ्यासः आवश्यकः, तदेव। उत्तमं महोदय, धन्यवादः। दिव्या महोदय, भवती वदति वा? नमस्ते महोदय, नमस्ते दिव्या। अहं मम नाम दिव्या। अहं मुम्बैपुर्यां वसामि। भारतीयविद्याभवनस्य कोविद शिक्षा कृतवती। श्रूयते भगिनि? सम्यक् रीत्या न श्रूयते महोदय। महोदय, हलो। भवत्याः ध्वनिः किञ्चित् न्यूना अस्ति भवत्याः ध्वनिः। चित्रमपि। हलो। इदानीं श्रूयते। किञ्चित् उच्चस्तरैः वदतु। आम्। अहं मुम्बैपुर्यां निवसामि।
भारतीयविद्याभवनस्य कोविद शिक्षा कृतवती almost 4 to 5 years पूर्वं वा? आम् पूर्वम् and संस्कृतसम्भाषणे संस्कृते सम्भाषणं कर्तुम् इच्छामि परन्तु न आगच्छति, मुखतः न आगच्छति। सरलमेव न आगच्छति, सरलरीत्या न आगच्छति। न आगच्छति। मोरोवर् आपर्चुनिटी न अस्ति। I mean, अन्यत् भाषा मातृभाषा यस्य वयं सम्भाषणं कुर्मः गृहे तस्य तदानीं संस्कृते न एव गृहे न भवितुम् अर्हति, सर्वेषां कृते नास्ति खलु तत्र। परन्तु अहं संस्कृतभाषे वक्तुम् अत्यन्त तीव्र इच्छा प्रकटितवती। तदेव एतत् कोर्स् अहं पञ्जीकृतं कृतवती। आम्, उत्तमं। सर्वे भवन्तु। सम्यक्। तत्र मुम्बै नगरे कुत्र वसति भवती? मुम्बै नगरे, बाम्बे, इण्डिया। मुम्बै नगरे कुत्र वसति? कुत्र वसति? ओके, सयन् एरिया। अहम् आगमिष्यामि। प्लीज डू कम। बाला महोदय अपि अस्माकं पुरातन छात्रा अस्ति। बहु सम्यक् रीत्या सम्भाषणं करोति। भवत्याः गृहम् आगम्य तत्र भवन्तौ सम्भाषणं कर्तुं शक्नुतः। सम्यक् भवति। उत्तमम् उत्तमं, धन्यवादाः महोदय। सुन्दरी महोदय, भवती वदति वा? नमस्ते महोदय। नमस्ते, सर्वेभ्यः नमस्कारः। मम नाम सुन्दरी। अहं कोयम्बत्तूर् नगरे अमृतमहाविद्यालयस्य सहवासे वसामि। मम पुत्री अपि इदानीं कक्षायाम् अस्ति। बहु सम्यक्। संस्कृतस्य अर्षसेवाकेन्द्रस्य संस्कृत कक्षायां सस्यम् अपि Lata. But Lata, I didn't finish. I finished the course, but I didn't write the exam. चिन्ता मास्तु, परीक्षायाः किमपि तत्र आवश्यकता नास्ति। धन्यवादः। अवगमनमेव आवश्यकं। सम्यक् संस्कृते सम्भाषणं कृत्वा इच्छा अस्ति। कर्तुम् इच्छा अस्ति। बहु सम्यक्, बहु सम्यक्, उत्तमं महोदय, धन्यवादाः। अस्माकं पुरातन छात्रौ नारायण महोदय, मीरा महोदय, भवन्तौ वदतः वा? सर्वेभ्यः नमस्काराः। नमस्कारः भगिनी। मम नाम मीरा। अहं बेङ्गलूरुनगरे, भारतदेशे बेङ्गलूरुनगरे वसामि। अहम् एका योगा शिक्षिका, गृहिणी अपि। गृहकार्यमपि सम्यक् रीत्या तत्र मा पश्यतु महोदय। कुर्वन्ती अस्मि इति अहं चिन्तितवती। सम्यक् एव भवति, चिन्ता मास्तु। शिक्षा संस्कृतभारत्याः शिक्षा परीक्षा उत्तीर्णा। अत्र हर्षसेवाकेन्द्रस्य मध्ये अहमपि सस्यम् इति एका कक्षा अस्ति।
सस्य मध्ये अहं पूर्वे पठितवती सस्यं कक्षायां शिक्षिका आसीत् इदानीं लता स्तरे मध्ये अभ्यासवर्गः चलितुम् अहं चलन्ती अस्मि इति अहं चिन्तितवती चालयति वा इदानीं इदानीं जुलै मासे प्रथम वारे सप्ताहे आरभ्य अभ्यासवर्ग लता कक्षायाः अभ्यासवर्गं चालयितुम् अहं चिन्तयामि चिन्तयति वा उत्तमम् उत्तमं बहु सम्यक् तत्र अभ्यासवर्गं तदनन्तरं गृहकार्यस्य तत्र कथम् इति तत्सर्वस्य कृते एव क्लेशः भवति खलु बहवः न भवन्ति तत्र आम् भगिनी कार्यस्य करेक्टिंग शोधनम् अहं न करोमि केवलं अभ्यासवर्गं चालयितुम् अहं प्रयत्नं करोमि आम् बहु सम्यक् महोदय उत्तमं धन्यवादाः सर्वे मम नाम नारायणः सा के वदन्ति मम डिट्टो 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 सम्यक् न अत्र सम्भाषणवर्गः अस्ति महोदय भवान् वक्तव्यमेव अहमपि योगशिक्षकः अपि अर्थसेवाकेन्द्रे अहमपि गृहणः पुनः एकवारं उक्तवती खलु सा गृहिणी इति उक्तवती खलु अहमपि गृहकार्यं करोमि इति वदतु इति बालामहोदय वदति अहं गृहकः बालामहोदय अहमपि गृहकः गृहकार्ये सहायं करोति सहायं कर्तुं प्रयत्नं करोति करोमि वा सम्यक् उत्तमम् सस्यवर्गे अपि शिक्षकः अस्मि इदानीम् अग्रिमे वर्षे अपि सस्यवर्गस्य शिक्षकः करोमि उत्तमं सस्यं वर्गः चालयति भवान् उत्तमं धन्यवादः वदतु महोदय वेदान्तशिक्षकः छात्रः अस्मि शास्त्रे छात्रः अस्मि वेदान्तछात्रः अस्मि उत्तमम् अत्र द्वे स्तः इदानीं द्वौ स्तः ये वेदान्ततः उदाहरणानि दातुं शक्नुवन्ति उत्तमं बिन्दु महोदय नमस्ते महोदय नमस्ते महोदय क्षम्यतां का महोदय अपि वेदान्तछात्रः आमां मीरा महोदय अपि क्षम्यतां त्रयः सन्ति बिन्दु महोदय वदतु नमस्ते महोदय मम नाम VS बिन्दु अहं बांग्लादेशे ट्रिची-नगरे वसामि अहं ट्यूशन् करोमि इदानीम् अहं MA संस्कृत शास्त्र विश्वविद्यालये सेकेण्ड् इयर् करोमि ओहो बहु सम्यक् सेकेण्ड् इयर् इदानीम् आरम्भम् अभवत् वा सेकेण्ड् इयर् उत्तमं भवत्याः काः विषयाः के विषयाः भवन्ति इदानीम् एतस्मिन् सेमेस्टर् मध्ये के विषयाः सेमेस्टर् नास्ति इयर्लि फस्ट् 1 इयर् ओ तादृशं वा चिन्ता मास्तु एतस्मिन् वर्षे के विषयाः फस्ट् इयर् what are the subjects you are asking आम् कादम्बरी ओ साहित्यं वा पारवतं शिशुपालं वैदिक मैथ्स एस्ट्रोलॉजी आयुर्वेदम and astronomy ज्योतिषशास्त्रं चम्पूरामायणं ज्योतिषशास्त्रं सम्यक् चम्पूरामायणं and
That's and Sanskrit history of Sanskrit language. ओ बहु सम्यक् तत्र व्याकरणम् and अलङ्कारशास्त्रम्. तत्र यूनिवर्सिटि नाम किं महोदय? मम नाम VS बिन्दु. भवत्याः नाम यूनिवर्सिटि नाम कुत्र? शास्त्रविद्यालय. शास्त्रविद्यालय नियर् तञ्जावूर्. ओहो ओके सम्यक् महोदय भवती शास्त्रा अपि यूनिवर्सिटि. उत्तमं धन्यवादाः महोदय भवती अपि अस्माकं कृते उदाहरणानि दातुं शक्नोति सम्भाषण नालेज् किञ्चित् किञ्चित् एव अस्ति चिन्ता मास्तु वयं सर्वे समान स्तरे स्मः चिन्ता मास्तु पत्रद्वारा पाठ्यक्रमः अस्ति वा पत्रद्वारा आन्लैन् द्वारा आन्लैन् द्वारा एग्जाम्स् अपि परीक्षाः अपि आन्लैन् द्वारा ओहो तु प्रथमवर्षे अपि तत्र किं गूगल् फार्म् मध्ये तादृशं मल्टिपल् चाय्स् आसीत् वा परीक्षा कृते Not understand, please. Oh, no. Was it a multiple choice exam or was it a written exam? How was it? Written exam. Oh, बहु सम्यक् उत्तमं धन्यवादाः 5 subjects are there. We are all are in written only. All are written only. बहु सम्यक् उत्तमं धन्यवादाः महोदय पुनः पृच्छामि मम तत्र उत्सुका किम् अहम् उत्सुका अस्मि तादृश ज्ञानस्य कृते तु अहं पृच्छामि पुनः पृच्छामि विद्या महोदय भवती वदति वा भवत्याः परिचयः नमस्ते मम नाम विद्या अहं कोयम्बतूर् नगरे वसामि मम माता सुन्दरी अस्ति महोदय अस्ति अहं विश्वविद्यालये कार्यं करोमि अहं पूर्वं सस्यं द्वारा संस्कृतं पठितवती अनन्तरं IIT रूर्की मध्ये सुभाषितं संस्कृतं पठितवती बहु सम्यक् आसीत् इति अहं श्रुतवती तत्र बहु सम्यक् आसीत् अनन्तरं IIT रूर्की मध्ये संस्कृतं थ्रू गीता 12 chapter पठितवती बहु सम्यक् तत्र संक्षेपरामायणमपि पाठयन्ति इति गीतासोपानं भगिनि गीतासोपानं अहमपि कृतवती रूर्की मध्ये IIT रूर्की द्वारा गीतासोपानस्य प्रथमभागं कृतवती ओ भवानी महोदय गीतासोपानं तत्र समानं वा तत्र तेषामपि अस्ति खलु संस्कृतभारत्याः अपि द्वेपि द्वयोपि समानं वा उत्तमं बहु सम्यक् तेषां संस्कृतभारत्याः तु साक्षात् कक्षाः भवन्ति IIT रूर्की कृते तत्र आन्लैन् द्वारा अस्ति खलु संस्कृतभारत्याः अपि कक्षा नास्ति पत्रजालद्वारा एव परीक्षा मध्ये साक्षात्कारः भवति अवगतम् तत्र आन्लैन् द्वारा तत्र प्रवेशः तत्सर्वेषां कृते आन्लैन् कक्षाः भवन्ति तादृशं न भवति वा गीतासोपानस्य कृते कक्षाः नासन्ति उत्तमं धन्यवादाः अवगतम् बाला महोदय अस्माकं पुरातनछात्रः वदतु महोदय नमस्ते इदानीं भवान् कुत्र अस्ति वदामि मम नाम बालसुब्रह्मण्यः अहं मुम्बै नगरे वसामि विल्लेपार्ले उपनगरे वसामि अद्य अहं गुरगांव नगरे अस्मि अहम् अधिकृतः लेखापालः आङ्ग्लभाषायां चार्टर्ड अकाउंटेंट अस्मि अहम् अनुराधा 1 इति IIT खड़गपुर अनुराधा तस्याः प्रियः अस्मि
अनुराधा 1 इति वा? आम् अनुराधा चौधरी अनन्तरम् अनुराधा 2 मम समीपे अस्ति अत्र मम समीपे अस्ति तस्याः प्रियः अस्मि धन्यवादः महोदय गुरुग्रामे तस्य गर्लफ्रेंड मिलित्वा क्या अनन्तरं वदामि आम् किञ्चित् अग्रे अग्रे गत्वा अनन्तरम् अहं लता कक्षा समापितवान् कमलं कक्षां पञ्जीकरणं कर्तुम् इच्छामि नारायण महोदयः न न प्रवेशं ददति किम् अभवत् महोदय? अस्माकं बाला महोदयस्य कृते किमर्थम्? अहं न जानामि अनन्तरम् अहं नारायण महोदय पृच्छामि साक्षात् पृच्छतु पञ्जीकृतं समये न कृतम् ओहो नारायण महोदय बाला महोदय तत्र आगम्य पुनः साक्षात् पृच्छति उत्तमं बहु सम्यक् तु अस्माकं सम्भाषणाभ्यासवर्गः अस्ति एतत् वर्गः एषः वर्गः तु प्रथमं किं कृतवन्तः तत्र वयं सम्भाषणस्य कृते बहवः अभ्यासाः अहं तत्र दृष्ट्वा अन्विष्य अहम् आगम्य अत्र अहं प्रयत्नं कृतवती अत्र कथं सम्भाषणं करणीयम् इति प्रयत्नं कृतवती परन्तु सम्यक् रीत्या न गतं तदेव तु इदानीम् अस्माकं कृते तदनन्तरं किम् अभवत् इति अस्माकम् एतत् पुस्तकं सम्भाषणसोपानम् इति पुस्तकं नीत्वा अत्र प्रथमं सर्वेषु पाठेषु तत्र प्रथमतया एकं सम्भाषणं भवति तत् सम्भाषणं नीत्वा वयं तत्र किं कुर्मः पश्यामः किं भवति इति तत्र तदनन्तरं तत्र अभ्यासाः भवन्ति अभ्यासान् दृष्ट्वा अग्रे इदानीं तादृशमेव वयं कुर्मः तत्र मध्ये मध्ये यदा प्रश्नाः भवन्ति वयं पृच्छामः मध्ये मध्ये वयं सम्भाषणं कुर्मः एतादृशमेव प्रश्नान् पृच्छामः उत्तरं दद्मः तादृशमेव सम्भाषणम् इदानीं वर्गः गच्छन् अस्ति तदनन्तरं तु एतत् पुस्तकं समापयित्वा अहं चिन्तितवती भाषापाकः इति पुस्तकत्रयम् अस्ति तयोः पाठनरीतिः कीदृशी अस्ति इत्युक्ते सम्भाषणरीत्या एव तत्र पाठनं भवति तु सम्भाषणसोपानं समापयित्वा तत्र अभ्यासाः सर्वे अभ्यासान् दृष्ट्वा यदि वयं गच्छामः भाषापाकं प्रति यदा वयं गच्छामः तत्र सम्भाषणं यदा वयं पश्यामः अस्माकं कृते तत्र प्रौढरीत्या कथं वदामः तत्सर्वम् अवगन्तुं शक्यते तादृशं यदि अन्यरीत्या अत्र अभ्यासं करोमि चेत् किं भवति इत्युक्ते तत्र क्लेशः भवति किमर्थम् इत्युक्ते तत्र इट्स् नाट् अ स्टाण्डर्ड् सिलेबस् सम्भाषणवर्गः इति तत्र स्टाण्डर्डैस् सिलेबस् इति नास्ति तु कथं करणीयम् इति अहमपि नूतनतया एव संस्कृते प्रविष्टा अस्मि नूतनतया इति न वक्तुं शक्यते वर्षत्रयम् अभवत् मम संस्कृत पठन आरम्भं तस्मात् सम्यक् वदन्ति भवती मम किम् अहं तु संस्कृतभाषायाः प्रिया अस्मि यथा बालामहोदय उक्तवान् तत्र प्रीतिः बहु अस्ति आसक्तिः बहु अस्ति अहं किं कृतवती अस्मि इत्युक्ते बहुषु स्थानेषु अहं पठनार्थम् अहं प्रवेशितवती अस्मि तत्र NSU मध्ये तत्र डिप्लोमा फङ्क्षनल् संस्कृत इति एका कक्षा आसीत्
तत्र अहं पठनार्थं गतवती इत्युक्ते आन्लैन् द्वारा एव अन्तर्जालं मध्ये एव। परन्तु तत्र किं भवति इत्युक्ते कथं सम्भाषणं सम्यक् भवितुम् अर्हति इत्युक्ते पुनः पुनः श्रोतव्यं। श्रुत्वा एव अस्माकं सम्भाषणमपि सम्यक् भवति। अनन्तरं किं भवति इत्युक्ते प्रथमतया यदा वयं वदामः तु सुलभरीत्या न आगच्छति, मुखतः संस्कृतेन सम्यक् रीत्या न आगच्छति, दोषाः बहवः भवन्ति, तत्र चिन्ता नास्ति। यदा वयं वदामः तु दोषाः भवेयुः, चिन्ता मास्तु। तत्र अहं सर्वेषां कृते एषः दोषः अस्ति, एतद् दोषः अस्ति, एतत् सम्यक् नास्ति इति यदि अहं वदामि तु कक्षा अग्रे न गच्छति। तु किं भवति इत्युक्ते यदा वयं वदामः तु यदि अग्रे अन्या कापि वदति, अन्यः कोऽपि वदति, यदा वयं शृण्मः तु तत्र अस्माकं दोषपरिवर्तनं वयमेव कर्तुं शक्नुमः। तदेव अस्माकं लक्ष्यं भवति। यदि वयं अत्र सम्भाषणसोपानं बहु सम्यक् पुस्तकमस्ति, अहं दृष्टवती। तत्र बहु सिस्टमेटिक् अप्रोच् अस्ति सम्भाषणस्य कृते। प्रथमतया इदानीं न आरम्भं कुर्मः, यतः पूर्वे एव आरब्धा आसीत् एषा कक्षा। परन्तु यदा अहं किं करोमि, अहं पूर्वपाठानाम् अहं मुद्रणं नीत्वा अहं प्रेषयिष्यामि। भवन्तः सर्वे स्वकीयं कर्तुं शक्नुवन्ति, चिन्ता मास्तु। यदि प्रश्नाः सन्ति चेत् पृच्छन्तु। यदि कक्षा मध्ये यदि अन्यविषये यदि वक्तुम् इच्छन्ति, केऽपि वक्तुम् इच्छन्ति, कापि वक्तुम् इच्छन्ति, चिन्ता मास्तु, वदन्तु। यतः सम्भाषणमेव अस्माकं लक्ष्यं, पठनं न लक्ष्यं। तत्र अस्माकं सम्भाषणं लक्ष्यम्, अस्माकम् अवगमनं लक्ष्यं। तु पृच्छन्तु, वदन्तु, मध्ये सम्भाषणं भवतु, चिन्ता मास्तु, सम्यक् एव। परन्तु सिलेबस् इत्युक्ते किम्? अस्माकं प्रथमं तु सम्भाषणसोपानपुस्तकं, तदनन्तरं पुस्तकानि तत्र पुस्तकत्रयम् अस्ति। तेषाम् एव अनुसृत्य एषा कक्षा प्रचलति। अन्यत् किमपि आवश्यकं चेत् तत्र चिन्ता मास्तु, पृच्छन्तु। सस्यं लता इव एषा कक्षा न भवति। परीक्षा भवति इति नास्ति, गृहकार्यं भवति इति नास्ति। किमर्थम् इत्युक्ते मम समीपे समयः नास्ति। गृहकार्यं दातुमपि समयः नास्ति, गृहकार्यं शोधनार्थमपि समयः नास्ति। तदेव क्लेशः। परन्तु मम आसक्तिः अस्ति, वक्तुं, श्रोतुं, पठनार्थम् आसक्तिः अस्ति। तु वयं सर्वे मिलित्वा सहपाठिनः भवेयुः इति मम इच्छा। तदेव तस्मादेव तु आरम्भं अद्यैव इदानीं 15 निमेषाः सन्ति। तु किं कुर्मः इदानीम् अहं नारायण महोदयस्य वृत्तान्तः लिसनं कुर्मः। श्रोतुम् इच्छामि। बालमहोदय कमलं कक्षायां प्रवेशं न ददामि। अहं भवतः तिरुवन्नामलैयस्य वृत्तान्तः श्रोतुम् इच्छामि। ओ आम्, भवन्तौ गतवन्तौ किल? इदानीमेव गतवन्तौ? आम्। कथमासीत्? ह्यः परह्यः दिनद्वयं वा? दिनद्वयं वयं तिरुवण्णामलैपुर्यां वयं उपस्थितौ। ज्येष्ठपूर्णिमा दिने परिक्रमा अपि कृतवन्तौ। उत्तमं। बहवः जनाः तत्र आसन्। उत्तमं।
then वर्षा प्रातःकाले कदा वर्षा अधिकवर्षाः कृतवान्? अधिकवर्षा अभवत् ओहो हो अधिकवर्षेभ्यः न गतवन्तौ वा? अहं वर्षा मध्ये गतवन्तौ ओहो सम्यक् उत्तमं त्रिवादने सार्धत्रिवादने पर्यन्तं वयं सम्पूर्णं कृतवन्तौ परिक्रमा समापनं कृतवन्तौ सम्यक् कदा स्टार्ट् कृतवान्? आरम्भं कदा अभवत्? कदा स्टार्टं कृतवान्? आश्रमः अस्ति दयानंद सरस्वती स्वामीजी स्वामिनः एक धर्मरक्षणा समिति रामु महोदय जानन्ति? रामु महोदयः जानाति इति अहम् अपि मन्ये। स्वामी ओंकारानंद सरस्वती आनंद स्वामी नरेश बाबू तत्र एडमिनिस्ट्रेटर। अहं न जानामि ओंकार महोदय जानामि। ओंकारानंद स्वामिनः स्थापितवान् इति धर्मरक्षणार्थं तत्र धर्मरक्षणार्थम् बहवः कोर्सेस् इत्युक्ते कक्षाः वा? कक्षाः विषया धर्मरक्षणविषया कक्षाः शिबिरमपि चालितवन्तः। तमिलनाडु प्रदेशे हिंदू धर्मरक्षणं करणीयम् इति बहु अमूल्यम् अस्ति। आम् निश्चयेन चिन्तनम् अस्ति तत्र। इदानीं किं कुर्मः? सर्वे अपि एकं प्रश्नं पृच्छन्तु। मीरा महोदयां वा नारायण महोदयं वा किम् एतेषां यात्रां प्रति एकं प्रश्नं पृच्छन्तु। प्रश्नः तु समाप्तः। नारायण महोदयं न पृच्छतु, मम कृते पृच्छतु। अहं मीरा महोदयं पृच्छामि। भवती कदा गिरिवलम् आरभ्य? इत्युक्ते what time? प्रस्तावना कदा इति वा? कदा ततः कदा आरम्भं कृतवती इति प्रश्नः। सार्धषड्वादने खलु? प्रभाते वा? वयं आरभ्य षड्वादनतः आरभ्य वयं सार्धदशवादने समाप्तं कृतवन्तः। तत्र रात्रौ एव। मध्याह्नकाले बहवः ग्रीष्म अस्ति, उष्णमधिकमस्ति, उष्णमासीत्। आम् उत्तमम्। एकं प्रश्नं सर्वेषां कृते भवन्तौ उत्तरं ददतु। भवती पादरक्षा विना पादरक्षणां चालयत्। आम् विना पादरक्षा विना रक्षे विना। ओहो बहु सम्यक्। तु उष्णकाले बालमहोदय कोट कथम्? अहं गत
गतसप्ताहे उक्तवान् अहमपि तिरुवण्णामले गिरिवलं कृतवान्। एप्रिल 2023 मध्ये अहं 3:30 प्रातःकाले 3:30 आरभ्य 8:30 पर्यन्तं चालितवान्। अनन्तरं मम पादौ क्लेशः अभवत् वा? बॉइल्स अभवत्। प्रथमवारं प्रथम एंड ओनली वारम्। अहमपि 6-7 टाइम्स कृतवान्। तु इदानीं तु भवन्तौ अवगच्छन्ति कथं करणीयम् इति। तत्र क्लेशः नास्ति। एकनिमिषं प्रश्नाः पृच्छामः। सर्वेषां कृते अवसरः प्राप्यते चेत् सम्यक् भवति। बालाजी महोदय भवान् पृच्छति वा किमपि प्रश्नः? केषां कृते अपि चिन्ता मास्तु, तत्रैव प्रश्नः भवतु इति न। भवान् तत्र कति दिनं यात्रा कृतवान्? 2 दिनं। दिनद्वयस्य कृते सम्यक्, उत्तमम्। आम्, धन्यवादः। बृहस्पतिवासरे आरभ्य भृगुवासरे समाप्तं पर्यन्तं। धन्यवादः। केवलम् अस्माकं कक्षायाः कृते एव एतादृशं कृतवन्तौ। अत्र स्थापनीयमिति अमूल्यम् अस्ति। पूर्णिमा एव चेंज कृतवान्। शैलेश महोदय भवान् पृच्छति वा? एकं प्रश्नम्। यात्रायां भवन्तौ स्वास्थ्य सम्यक् अस्ति वा? बहु सम्यक् आसीत् महोदय, किञ्चित् कोऽपि क्लेशः नास्ति। उत्तमं, स्वास्थ्यः सम्यक्, उत्तमं, धन्यवादः महोदय। स्वप्ना महोदय भवती पृच्छति वा? बेङ्गलूरु नगरात् भवन्तौ कथं तिरुवण्णामलै नगरे गच्छति? कार्याने वा? मीरा महोदय भवती अपि चालयति वा? आमाम्, इदानीं न, मीन्स् दिस् टैम् नो। दट् मीन्स् एतत् वारं न कृतवती? एतत् वारं न। एतस्मिन् वारे वा? ओहो, अहमपि दृष्ट्वा एव वक्तव्यं। वदामि। वाहने वा? अवसरे न श्रूयते राममहोदय। वाहने वा? योर वेहिकल? स्वस्य वाहनं वा? स्वयं वाहने। स्वस्य वाहने वा? उत्तमं। मम कृते नारायण महोदय क्रीणितवान्। क्रीतवान् वा? फ्री ड्रैवर् अस्मि। शॉफर्। उत्तमं। तत्र कः चालकः? उपहारं दत्तवान्। वाहनचालकः। चालकः, उत्तमं। निःशुल्क चालकः। निःशुल्कः वा? निःशुल्कः चालकः। वाहनस्य नाम? एक्सेंट, हुंडई एक्सेंट। सम्यक्। नवीनवाहन नास्ति महोदय, 5-7 नववर्ष अभवत्। अस्तु परन्तु उत्तमं। संहित महोदय भवान् पृच्छति वा? I'm just able to comprehend 50% of the conversation. एकः प्रश्नः किमपि भवान् आङ्ग्लभाषायां वदतु, अहम् अनुवादं करोमि, भवान् पुनः पृच्छतु, चिन्ता मास्तु। What was the purpose of his visit? किमर्थं तत्र गतवान् भवान्, किमर्थम् इति पृच्छतु महोदय। किमर्थं? पौर्णिमे दिने तिरुवण्णामलै अग्निभूतलिङ्ग
शिवस्य आ, सो पौर्णिमे दिने पौर्णिमा दिने पौर्णिमा दिने आ, गिरि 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 मौण्टन् अस्ति न गिरिवलम गिरिवलं you do a pradakshina of the mountain which is 14 kilometers. The mountain is treated as the Shiva. तत्र तत्र गिरिः एव लिङ्गम् इति तत्र नीत्वा तस्य सम्पूर्णं प्रदर्शनं भवति प्रदर्शनं करोमि पौर्णिमा दिने तदेव पौर्णिमा दिने यदि वयं प्रदर्शनं कृतवन्तः चेत् बहवः लाभाः सन्ति इति अस्माकं पूर्वजनाः ऋषिमुनयः उक्तवन्तः शास्त्रे अपि तदेव करणीयम् इति पौर्णिमा दिने बहिः आगच्छन्तु आध्यात्मिकरीत्या कोऽपि कार्याणि करोतु कुर्वन्ति चेत् बहु लाभः अस्ति इति शास्त्रे मनसः शान्तं भवति इति 14 किलोमीटर् सन्ति तत्र पादरक्षां विना कृतवन्तौ पादरक्षणा विना कृतवन्तौ सर्वे मोस्ट्लि सर्वे अपि पादरक्षणा विना कृतवन्तः केचन जनाः क्लेशमस्ति चेत् पादयोः क्लेशमस्ति चेत् ब्लिस्टर् अस्ति चेत् वेदना अस्ति चेत् जनाः पादरक्षा स्वीकृत्य चलितवन्तः गिरिवले 14 किलोमीटर् सन्ति गिरिवले 8 शिवलिंग भवति कुबेरलिंग इंद्रलिंग वायुलिंग अग्निलिंग सूर्यलिंग 8 लिंग भवति अस्ति सन्ति तो एतस्मिन् दिने अग्निलिङ्गस्य कृते सम्यक् भवति वा तस्य कृते अष्टद्वारपालक वदनीयं तत्र 8 लिंग भवति गिरिवले in 8 different directions आवरणे अष्टदिक् पूर्व इंद्र दक्षिण यम अवगतम् दिशापालकाः उत्तरे कुबेर दक्षिणे यम ओहो अवगतम् इदानीम् अवगतं सम्यक् निरुक्तलिङ्गं महोदय भवान् अवगतवान् वा किम् अभवत् इति सुमित् महोदय उत्तरम् अवगतवान् वा अवगन्तुं Yes, I am able to comprehend. Yeah. उत्तमम् प्रथमस्तरं तदेव उत्तमम् रामचन्द्रन महोदय भवान् पृष्टवान् खलु किमपि अन्यत् अस्ति वा प्रश्नः अन्यः तत्र रमणाश्रमं गच्छति वा गतवन्तः द्वयं पुस्तकमेव क्रीतवन्तः पुस्तकत्रयं वयं क्रीणितवन्तः एका संस्कृते नोचुर् महोदयः रचितवान् किं पुस्तकस्य नाम अहं I will get it गृहीत्वा आगच्छतु पुस्तकयोः नाम पुस्तकस्य तत्र द्विवचने किञ्चित् क्लेशः तस्मादेव अहं चिन्तयामि सम्यक् उत्तमम् रीटा महोदय मीरा महोदय आगमनपर्यन्तं भवती पृच्छतु नारायण महोदय नारायण महोदय भवान् उक्तवान् लिङ्गः अग्निभूतः तादृशं उक्तवान् अहं न अवगतं तस्य अर्थः कः पञ्चभूतलिङ्गम् अस्ति वा वायु आकाशः जलम अग्नि पृथ्वी तिरुवण्णामलै अग्निलिंगम
ओहो स्थलमस्ति। अग्निस्थलं काञ्जी भूस्थलं काञ्ची एकाम्बरेश्वर चिदम्बर श्रीरङ्गं श्रीरङ्गं जल कल अद्भुतम् ओ जम्बुलिङ्गेश्वर जम्बुकेश्वर अस्तु अस्तु शैलं श्रीशैलं चिदम्बरं व्योम आकाशलिङ्गम् ओ चन्द्रम् आकाश सो पञ्चभूतलिङ्गम् अस्तु अपि च 12 ज्योतिर्लिङ्गम् आम् ज्योतिर्लिङ्गं 12 ज्योतिर्लिङ्गम् पञ्चभूतलिङ्गं सर्वे दक्षिणप्रदेशे अभवत् सन्ति ज्योतिर्लिङ्गं उत्तरप्रदेशे उत्तरभागे महाराष्ट्र राज्ये अपि अस्ति महाराष्ट्रराज्ये अपि अस्ति। महाराष्ट्रराज्ये श्रीशैलं श्रीशैलं is also ज्योतिर्लिङ्गम् अपि अस्ति श्रीशैलं आन्ध्रप्रदेशे श्रीशैलं ज्योतिर्लिङ्गम् अस्ति च रामेश्वरम, भीमाशंकर, काशी। तत्र शक्तिपीठमपि अस्ति श्रीशैलं शक्तिपीठमपि अस्ति। अत्र पश्यतु महोदय, रामु महोदय, सर्वे पश्यतु, आत्मानुभूति रसायनम् इति आत्मानुभूति रसायनं संस्कृतेन रचितमस्ति वा? रचितं ग्रन्थं महोदयः महर्षि महर्षेः रचितवान्। अनुवादं नोचूर् महोदय, रमणतीर्थ नोचूर् महोदय कृतवान्। अत्र पुस्तके तत्र मूलमपि अस्ति, अनुवादमपि अस्ति वा? मूलं तमिळ् मध्ये अस्ति वा? अत्र तमिळ् भाषा नास्ति, केवलं संस्कृतभाषा एव, सरलरीत्या लिखितवान् भवान्। ओहो, बहु सम्यक्। यदा भवती पठति मध्ये मध्ये अत्रापि वाक्यत्रयं वा वाक्यपञ्चमं वा वदतु, वयम् अनुवादं कर्तुं प्रयत्नं कुर्मः तत्र अवगन्तुं। बहु सम्यक्, उत्तमम्। कञ्चन महोदय, भवत्याः प्रश्नः अस्ति वा? प्रश्नः? आं महोदय, नारायण महोदय, मीरा भगिनी कक्षाया ग्रुप् मध्ये किञ्चित् यदि चित्रम् अस्ति स्थापयतु। यदि चित्रम् अस्ति इति न भवति, तत्र चित्राणि तु भवन्तु, प्रेषयन्तु। बहूनि चित्राणि सन्ति, कृपया प्रेषयताम्। सर्वं प्रेषयितुं शक्नोति? प्रेषयतु। तदुपयुज्य अन्याः प्रश्नाः भवेयुः इति मम। वयं सर्वं मिलित्वा अपि दर्शनं कर्तुं शक्नुमः। सम्यक्, आगच्छतु, बेङ्गलूरुनगरे आगच्छतु। अहं नवम्बर् मासे आगच्छामि। मम गृहे कृपया आगच्छतु भगिनी। अहं नवम्बर् मासे आगमिष्यामि। आगच्छतु, सर्वेषामपि इन्विटेशन्, आमन्त्रणमस्ति। आमन्त्रणं निमन्त्रणं का भेदः? न वक्तुं शक्नोमि, झटिति न अवगन्तुं शक्नोमि। आमन्त्रणं निमन्त्रणं वा? तत्र उपसर्गद्वयमस्ति खलु? आङ् इति अस्ति एकं, नि इति उपसर्गः अस्ति तत्र। तु आङ् इत्युक्ते तत्र इति आमन्त्रणम् इति इन्विटेशन् सम्यक् रीत्या अवगन्तुं शक्यते। निमन्त्रणमपि इन्विटेशन् एव भवति, परन्तु तत्र किञ्चित् कमाण्ड् इति रूपेण अपि भवति। यु शुड् बि देर् इति तत्र निमन्त्रणम् इति अस्ति। आमन्त्रणमिति यु मे कम्, प्लीस् कम् इति अस्ति। निमन्त्रणं मध्ये यु शुड् कम्, यु मस्ट् कम् इति निमन्त्रणमस्ति। निमन्त्रणमस्ति वा? सम्यक्, उत्तमम्। अस्तु, भवानी महोदय, प्रश्नः अस्ति वा?
कोऽपि प्रश्नः? नास्ति वा इदानीं महोदय? चिन्ता मास्तु। सुन्दरी महोदय, भवती किमपि पृच्छति वा? नारायण महोदय, मीरा महोदये, गिरिवलस्य अनुभूति कथम् आसीत्? किञ्चित् क्लेशमेव। 10 किलोमीटर् दूरतः टिल् 10 किलोमीटर्स् 10 किलोमीटर् पर्यन्तं कोऽपि क्लेशः नास्ति। अन्तिमभागं किञ्चित् क्लेशम् क्लिष्टकरमस्ति वा? क्लिष्टकरमस्ति। वै किमर्थम् इति वयं चिन्तितवन्तः चेत् अत्र न्यून शिलाखण्डाः भूमौ उपस्थितः शिलाखण्डाः उपस्थिताः। पादौ what you call it is तीक्ष्णः अस्ति। तीक्ष्ण automatic acupressure acupressure भवति। किञ्चित् क्लेशम् अस्ति। चिन्ता नास्ति, सर्वे चलन्ति खलु। रोचकरमेव। रुचिकरमस्ति वा? उत्तमम्। महोदय, 8 पर्यन्तं रात्रौ 8 पर्यन्तं बहूनि जनानि आगच्छन्ति। बहवः जनाः 3 लक्ष जनाः आगच्छन्ति। लक्षत्रयं वा? जनाः आगच्छन्ति। ओहो। शो द वीडियो प्रेषयामि। निश्चयेन महोदय, बहु सम्यक्। चित्रं प्रेषयामि। उत्तमम्। Congested. It is congested. But this is okay. You should go on Chaitra Purnima or Kartika Purnima. It will be only 30. Chaitra Purnimayaah dine gatavantau. Then you don't have to walk. No, why are you complaining? You just have to stand. They'll carry you. They push me away. They push me away. Chaitra Purnima, Kartika Purnima, you don't have to walk. You have to just stand there. People will take you. तत्र मुम्बै नगर्यां तत्र Tiruvannamalai nagaram completely banda kritavan for Chaitra Purnima. No vehicles are allowed inside and cannot go out. No, that anyway, every Girivalam, I didn't know that. Every Girivalam, they'll stop the vehicles by 2 o'clock. सौम्या कुमार महोदय, भवान् वदति वा? अस्माकं समयस्य इदानीं, परन्तु सर्वेषां कृते अवसरः प्राप्यते इति चिन्तयित्वा तदेव क्लेशः। क्षम्यताम्। गिरिप्रदक्षिणसमये विश्रामस्य अनुकूलाः सन्ति वा? विश्रामानुकूलस्य what is that? Hotels. भोजनालयः उपहारगृहाः गृहाणि बहवः सन्ति। मेलन भवति। मेला भवति। मेला अपि अस्ति वा? सम्यक्। मेला अस्ति। तु तत्र इट्स् लाइक ए बिग मेला। सर्वे बहूनि भोजनालयाः सन्ति। आसन्दाः अत्र इतस्तः सर्वे प्रदेशे आसन्दाः सन्ति। कुर्ची स्टोन् बेञ्चस् इति वा? कुत्र अन्नदानः भवन्ति? See, basically, became famous after Rajnikant's movie. महोदय, सम्भाषणाभ्यासवर्गः अस्ति। संस्कृतसम्भाषणम्। रजनीकान्तस्य चलनचित्रम् अन्नामलयपर्यन्तं गिरिवलं बहूनि फेमस् व्हाट यू से प्रसिद्धाः भवन्ति।
रजनीकान्त एव प्रसिद्धं कृतवान् वा? चलनचित्रं पर्यन्तं गिरिवलं सर्वे गिरिवलं विद्युत् दीपं रजनीकान्त एव स्थापयितवान्। ओ स्थापितवान्। सम्यक्। अरुणाचल इति भूमेर् आध्यात्मं हृदयमिति हृदयम् इति आध्यात्म स्टडीस् तस्य हृदयम् अरुणाचलम् इति पुराणानि गायन्ति। अरुणाचलगृहे बहूनि सिद्धाः अपि सन्ति। बहवः सिद्धाः इदानीमपि सन्ति भवन्ति इति सर्वे जानीमः, परन्तु दृश्यते न, बहिर्न आगच्छन्ति। अन्ते स्थितवन्तः वा? गुहे मध्ये स्थितवन्तः। ओहो। कल्याणार्थं तपः कृतवन्तः सन्ति। जनाः रजनीकान्तेन प्रभावितेन अरुणाचलस्य नहीं, रजनीकांत अरुणाचलं रजनीकान्तस्य प्रभावितः। अरुणाचलेश्वर रजनीकान्तेन प्रभावितः। तपोमण्डलम् इति प्रसिद्धं महोदय। पाश्चात्यदेशे पॉल ब्रेंटन यदि नाम महर्षेः बहूनि दिनानि अरुणाचलमध्ये तिरुवण्णामलै भवे he was there. So अभवत् इति तपः कृतवान् लोककल्याणार्थं। महर्षि इति वयं सर्वे जानीमः। तदेव that's why तत् कारणात् अरुणाचलं तिरुवण्णामलै प्रसिद्धा। गिरिवलं मार्गे बहूनि आश्रमः सन्ति। बहवः आश्रमाः सन्ति। स्वामिनः रमणमहर्षि आश्रमः, शेषाद्रि आश्रमः, then ashramam, then this thing, Nityananda Swami Balayogi, Shiva Balayogi ashramam, then Arunagiri Nathar iti ek mahan santah api upastitha. Bhavatah ashramah api atra asti. शत मार्गे आश्रमं सन्ति। आश्रम अस्ति। 100 meters you'll find an ashram. प्रतिशत किलोमीटरं प्रतिशत मीटर मीटर वा? ओ 100 meters every 100 meters. किलोमीटर नास्ति, अधिकं भवति। बहवः सन्न्यासिनः भिक्षुकाः अपि सन्ति। ओहो, सम्यक्। दिव्या महोदयां पृच्छामः वा? प्रश्नः अस्ति वा दिव्या महोदय? विना प्रश्ने न वदामि। दिव्या महोदय अस्ति वा? प्रश्नमस्ति। किं तौ गिरिवलपरिक्रमा कृतवन्तौ पर्यन्तं पूर्वं महोदय न श्रुतवान्। न श्रूयते। उच्चैः वदतु। हलो, वदतु। गिरिवलपरिक्रमा पर्यन्तं पूर्वं वा तिरुवण्णामलै मन्दिरं गतवन्तौ किल? न, प्रवेशं नास्ति। ओहो, बहवः जनाः सन्ति खलु, प्रवेशं नास्ति। अत्र अनुमतिः नास्ति वा? तत्र क्यू मीन्स्
what do you say? आवलिः आवलिः अस्ति, नाम आवलिः दीर्घा अस्ति, आवलिः दीर्घा अस्ति। परन्तु तौ द्वे दिने तत्र उषितवन्तः। निवासितवन्तः। एकदिनं ह्यः वयं मूल अरुणाचलमन्दिरम् अस्ति खलु, मूलमन्दिरम् आदि अरुणाचलमन्दिरं, तस्य दर्शनं स्वीकृतवान्। सम्यक्, उत्तमम्। नून अरुणाचल मंदिर कुत्र अस्ति? प्रैमरी समीपमेव, मन्दिरस्य समीपमेव प्रधानमन्दिरम् इति पृच्छति। प्रधानमन्दिरस्य 2 किलोमीटर् दूरे। गिरिवलपन्दादेव। गिरिवल goes to that. गिरिवलं पूर्वदिक्। तस्य पूर्वमेव भवति वा? अस्मात् पूर्वमेव भवति। अरुणाचलमन्दिरम् इन्द्रलिङ्गं समीपे। बिन्दु महोदय भवती पृच्छति वा? गिरिवलं गमनसमये सिद्धस्य दर्शनं प्राप्तं वा? बहवः सिद्धाः मार्गे मिलितवन्तः। रमणाश्रमे वा? भगिनी, रमणाश्रमे सिद्धाः सन्ति वा इति प्रश्नः वा? बहवः सिद्धः अस्ति खलु। रमणाश्रमे एका मेडिटेशन् सेण्टर्, ध्यानशाला अस्ति वा? ध्यानशाला अस्ति। तत्र बहवः सिद्धाः साधवः बहवः ध्यानं कृतवन्तः सन्ति। तदर्थं बहवः सिद्धाः बहवः साधवः अहं न जानामि। How do you identify? कः साधुः कः न इति न जानन्ति। सत्य साधवः एव you can't recognize. परिचयः न प्राप्यते, सुलभरीत्या न परिचयं प्राप्यते। अवगतम्। छायावस्त्र साधुः अहं दर्शयामि, न कषायवस्त्रं न धरितवान् साधु अहं न दर्शयामि। तस्य रूपेण एव परिचयः प्राप्यते। सत्यसाधवः कषायवस्त्रं न धारयामि, न धारयन्ति। सत्यं। बाला महोदय, भवतः बहवः प्रश्नाः भवन्ति, अन्ते पृच्छतु। एकवारम् अहं विद्या महोदयां पृच्छामि। प्रश्नः अस्ति वा महोदय? भवन्तौ गिरिवलं गन्तुं समये तूष्णीं चलति वा अथवा मन्त्रजपं कृत्वा चलति वा? मन्त्रजपं, ध्यानं, रुद्रं कृत्वा वयं चलितवन्तः। sometimes कदाचित् वयं तूष्णीमपि किमपि न कृतवन्तः। तूष्णीं मौनं धारयित्वा वयं अन्तर्ध्याने चलितवन्तः। बहु सम्यक्। प्रश्नः अपि सम्यक्, उत्तरमपि सम्यक्। ओम नमः शिवाय। सन्ध्या महोदय, भवत्याः प्रश्नः वा अस्ति वा? वेदर् इति शब्दस्य संस्कृते किं? वातावरणं। वेदर् इति अन्यदपि अस्ति, वातावरणम् इति इदानीं कृते भवती पृच्छतु, अहं पश्यामि।
तत्र वातावरणं कथम् आसीत्? वर्षाः अभवत् वर्षा वर्षा अपि आसीत्, परन्तु ग्रीष्ममपि आसीत् वा महोदय? उष्णमपि आसीत्? वर्षापूर्वं raining around 8 o'clock. वर्षापूर्वं इत्युक्ते 4 5 तीव्र उष्णमस्ति। तदनन्तरं वर्षा अभवत्। सम्यक् रीत्या चलितुं वयं चलनं कृतवन्तः, बिकास् वर्षावस्त्रं तत्र वर्षातः तत्र प्रोटेक्शन् वर्षावस्त्रं वयं चलितवन्तः। अहं पश्यामि वेदर् कृते किं भवति इति वातावरणम् इस् एन्वैरन्मेण्ट्। वेदर् कृते तापमानं वा? तापमानम् इति तत्र तापम् इत्युक्ते उष्णार्थं भवति। वेदर् कृते कथम् इति अहं दृष्ट्वा वदामि। पुनः अग्रिमायां कक्षायां पुनः पृच्छतु महोदय। अथवा मम बुद्धेः स्थितिः किञ्चित् सम्यक् न भवति। स्मरणार्थं किञ्चित् क्लेशः, तदेव। गणितशिक्षकी अस्ति? गणितशिक्षिका अस्मि। तत्र गणितार्थं क्लेशः नास्ति खलु, तत्र पैटर्न्स् भवति। तत्र स्मरणं किञ्चित् अन्यदस्ति। वातावरण एव वेदर अस्ति। वातावरणमेव वा? आम्। हिंदी भाषायामपि वातावरणमेव वदन्ति वा? संस्कृत शब्दकोश पश्यामः, वातावरण इंग्लिश वेदर। परन्तु यदा वयं वार्तां पश्यामः, हिंदी भाषायां वार्तां पश्यामः, तत्र वेदर् कृते किं वदन्ति ते? वातावरणमेव वा? हवामान, मौसम। आं महोदय, मौसम अस्ति, परन्तु अहं न जानामि इदानीं हिंदी शुद्ध भाषायाः शब्दः अस्ति अथवा उर्दू भाषायाः शब्दः अस्ति मौसम। पश्यामः, सर्वे पश्यामः। अहमपि पश्यामि। अस्तु, उत्तमम्। इदानीं वयं स्थगयामः, अथवा अग्रिमदिनमेव आगमिष्यति मह्यं तु। एकवारं शान्तिमन्त्रम् उक्त्वा गच्छामः। अग्रिमायां कक्षायां मिलामः। सर्वेषां कृते शुभाशयाः। किमपि क्लेशः अस्ति, किमपि सजेशन् अस्ति चेत् कृपया गणे स्थापयन्तु। दृष्ट्वा वयं सर्वे मिलित्वा एव अग्रे गच्छामः। चिन्ता मास्तु। कञ्चन महोदय, भवती वदति वा शान्तिमन्त्रम्? आं महोदय। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ओम। श्री गुरुभ्यो नमः। हरिः ओम।